ॐ वशितेन्वमग्गुस्ताः हनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसविधप्रासापि यस्य स्मृत्यादरामो ज्ञातपोः मक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशना यद्युदन्तु मया देव परिपूर्णं तदस्तु ते। अनेन यदा सङ्कल्पितहोमेन भगवान् सर्वात्मकः अग्निस्थः श्रीमन्नारायणः प्रीयताम् इत्यक्षतोदकं विसृजेत्। आसनाद्यन्तपूर्णान्तं हवनं मया कृतं द्रव्यहीनं क्रियाहीनं मन्त्रहीनं भक्तिकं तत्सर्वं क्षम्यतां देवदीनं मामात्मसात्कुरु। यज्ञेश्वरः सुप्रीतः सुप्रसन्नो वरदो भवतु। साष्टाङ्गं प्रणम्य ओं प्रद्युम्नाय नमः, ओं अनिरुद्धाय नमः। ॐ याते भगवन्तं प्रार्थयेत्। तर्पितोऽसि विभोवत्या होमेन नरमध्यक होमद्रव्ये सिद्धे प्रसात्कुरु भक्त्याय विहितं यदा शक्ति यदापि आराधन्तवेदे गृहाण पुरुषोत्तम उपचारापदेशेन कृतान् हरहर्मया अपचारान् मां सर्वान् क्षमस्व पुरुषोत्तम। भूमौ स्त्रैतपादानां भूमिरेव ब्रह्मणं त्रैभिः प्रतिपन्नानां त्वमेव शरणं विभो। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीयादाद्रि लक्ष्मीनारसिंहस्वामि दिव्य चरणारविन्दार्पणमस्तु। मङ्गलनीराय मङ्गलं गुणसिद्धवे मङ्गलानां निवासाय यादाद्रीशाय मङ्गलं मङ्गलं चक्रराजाय महनीय गुणाब्धये पद्मनाभगरां भोजापरिष्काराय मङ्गलं काहे विक्रोधकाराय कल्याणगुणशालिने माणिप्रमथनायास्तु महावीराय मङ्गलं मङ्गलाशासनपरे सदाचार्यलोकमैः सर्वैः पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। गोविन्द।